श्रीगणेशस्तोत्रम् व्यास उवाच। देवान्तकस्य चरितं श्रुतं भक्त्या तवाननात्। इदानीं वद मे ब्रह्मन् नरान्तकविचेष्टितं। क उवाच। शृणुष्वावहितो ब्रह्मन् सम्यक् सत्यवती सुत। कथयिष्येऽधुना तत्तु दृष्ट्वा ते परमादरम्। नरान्तको महिं गत्वा ननादैत्यगणान्वितः। चकारकदनं राज्ञां मारयामास काश्चन। सर्वे तं शरणं याता दृष्ट्वा राज्ञो हतान् बहून्। यत् यत् सैन्यं पश्यति स्म तत्तद् याति दिशो दश। यथा ज्ञानेन चाज्ञानं यथा सूर्योदये तमः। एवं भूमण्डलं सर्वं वशे चक्रे नरान्तकः। एतूतं शरणं यातास्तदीयत्वात्पदे स्थितः। एहतास्तत्सुतास्तेन स्थापितः करदः कृतः। एतु युद्धोद्यता भूपास्तेऽपि सेवाकृतो भवन्। तेषां पदेषु दैत्यांशो स्थापयेत् स्वस्य सम्मतान्। पालयामास पृथिवीं समुद्रवलयाङ्किताम्। आतङ्कभारसन्तप्ता देवदानवकिन्नरः। मुनयो युर्गिरिगुहां यज्ञस्वाध्यायवर्जितः। वेदत्यागस्य दोषेण मनसा चाभ्यसंश्रुतिः। आतङ्काक्रान्तमनसो न तपस्याञ्च चक्रिये। ततो नरान्तको दैत्यान् नागलोकजिगीषया। प्रस्थापयत् सुबलिनो नानामायाविशारदान्। ते तार्क्ष्यरूपः संयाता बभक्षुरुरगोत्तमान्। असङ्ख्याता भक्षितास्तैः ततः शेषो ययौ पुरः। मुक्ता फलानि रत्नानि सह नागाङ्गनायुतः। अनेकदिव्यवस्त्राणि प्रगृह्य रुचिराणि सह। तानि सर्वाणि दत्वैव सामचक्रे सुरैः सह। शासनं परिजग्राह नरान्तकसमीरितम्। करभारं वार्षिकं स स्विचक्रेऽनन्तशीर्षकः। तथापि दैत्यस्तत्राप्य स्थापयद्दैत्यपुङ्गवम्। अनेकदैत्यसहितं सर्वाध्यक्षं रसातले। आज्ञापयामास च तं तत्रस्थं स नरान्तकः। यदैव विकृतिं पश्येरुरगाणां तदैव नः। दूतमुखात् सूचयस्व हनिष्यामोऽखिलानहीन्। इत्थं शिक्षाप्यतं ते तु दैत्यः सर्वे नरान्तकम्। मृत्युलोके स्थितं याता वृत्तान्तं सर्वमब्रुवन्। नरान्तकः सदा प्रैषिन् मृत्युपाताललोकजम्। देवान्तकाय वृत्तान्तं सर्वस्यायमनुष्ठितम्। उपायनानि सर्वाणि स्वर्लोके दुर्लभानि च। देवान्तकोऽथा प्रैषेत्तं दुर्लभं यच्च भूतले। एवं त्रैलोक्यराज्यं तौ चक्राते परमामुदा। सोमकान्त उवाच। कथमेतौ हतौ केन रूपेण तद्वदस्व मे। केनास्त्रेण च शस्त्रेण ह्यवतारेण केन च। भृगुरुवाच
एवमेव कृतप्रश्नो व्यासमुचे चतुर्मुखः। यां कथां परया प्रीत्या तामेव त्वां ब्रवीम्यहम्। कौवाच दुर्जयौ वरगर्भौ तौ येन रूपेण घातिनौ। येनावतारेण मुने येन शस्त्रेण चास्त्रतः। सम्प्राप्ता ब्रह्मणा लोका देवाश्च स्वपदे स्थितः। तत्सर्वं कथयिष्यामि सादरं श्रूयतां मुने। व्यास उवाच देवान्तकस्य चरितं श्रुतं भक्त्या तवाननात्। इदानीं वद मे ब्रह्मन् नरान्तकविचेष्टितं। कौवाच शृणुष्वावहितो ब्रह्मन् सम्यक् सत्यवती सुत। कथयिष्येऽधुना तत्तु दृष्ट्वा ते परमादरम्। नरान्तको महिं गत्वा ननादैत्यगणान्वितः। चकारकदनं राज्ञां मारयामास काश्चन। सर्वे तं शरणं याता दृष्ट्वा राज्ञो हतान् बहून्। यत् सैन्यं पश्यति स्म तत्तद् याति दिशो दश। यथा ज्ञानेन चाज्ञानं यथा सूर्योदये तमः। एवं भूमण्डलं सर्वं वशे चक्रे नरान्तकः। एतूतं शरणं यातास्तदीयत्वात्पदे स्थितः। एहतास्तत्सुतास्तेन स्थापितः करदः कृतः। एतु युद्धोद्यता भूपास्तेऽपि सेवाकृतो भवन्। तेषां पदेषु दैत्यांसो स्थापयेत् स्वस्य सम्मतान्। पालयामास पृथिवीं समुद्रवलयाङ्किताम्। आतङ्कभारसन्तप्ता देवदानवकिन्नरः। मुनयो युर्गिरिगुहां यज्ञस्वाध्यायवर्जितः। वेदत्यागस्य दोषेण मनसा चाभ्यसंश्रुतिः। आतङ्काक्रान्तमनसो न तपस्याञ्च चक्रिये। ततो नरान्तको दैत्यान् नागलोकजिगीषया। प्रस्थापयत् सुबलिनो नानामायाविशारदान्। ते तार्क्ष्यरूपः संयाता बभक्षुरुरगोत्तमान्। असङ्ख्याता भक्षितास्तैः ततः शेषो ययौ पुरः। मुक्ता फलानि रत्नानि सह नागाङ्गनायुतः। अनेकदिव्यवस्त्राणि प्रगृह्य रुचिराणि सह। तानि सर्वाणि दत्वैव सामचक्रे सुरैः सह। शासनं परिजग्राह नरान्तकसमीरितम्। करभारं वार्षिकं स स्विचक्रेऽनन्तशीर्षकः। तथापि दैत्यस्तत्राप्य स्थापयद्दैत्यपुङ्गवम्। अनेकदैत्यसहितं सर्वाध्यक्षं रसातले। आज्ञापयामास च तं तत्रस्थं स नरान्तकः। यदैव विकृतिं पश्ये रुरगाणां तदैव नः। दूतमुखात् सूचयस्व हनिष्यामोऽखिलानहीन्। इत्थं शिक्षाप्यतं ते तु दैत्यः सर्वे नरान्तकम्। मृत्युलोके स्थितं याता वृत्तान्तं सर्वमब्रुवन्। नरान्तकः सदा प्रैषिन् मृत्युपाताललोकजम्। देवान्तकाय वृत्तान्तं सर्वस्य यमनुष्ठितम्।
उपायनानि सर्वाणि स्वर्लोके दुर्लभानि च देवान्तकोऽथा प्रैषितं दुर्लभं यच्च भूतले एवं त्रैलोक्यराज्यं तौ चक्राते परमामुदा सोमकान्त उवाच कथमेतौ हतौ केन रूपेण तद्वदस्व मे केनास्त्रेण च शस्त्रेण ह्यवतारेण केन च भृगुरुवाच एवमेव कृतप्रश्नो व्यासमुचे चतुर्मुखः यां कथां परया प्रीत्या तामेव त्वां ब्रवीम्यहम् कौवाच दुर्जयौ वरगर्भौ तौ येन रूपेण घातिनौ येनावतारेण मुने येन शस्त्रेण चास्त्रतः सम्प्राप्ता ब्रह्मणा लोका देवाश्च स्वपदे स्थितः तत्सर्वं कथयिष्यामि सादरं श्रूयतां मुने व्यास उवाच देवान्तकस्य चरितं श्रुतं भक्त्या तवाननात् इदानीं वद मे ब्रह्मन् नरान्तकविचेष्टितं कौवाच शृणुष्वावहितो ब्रह्मन् सम्यक् सत्यवती सुत कथयिष्येऽधुना तत्तु दृष्ट्वा ते परमादरम् नरान्तको महिं गत्वा ननादैत्यगणान्वितः चकारकदनं राज्ञां मारयामास काश्चन सर्वे तं शरणं याता दृष्ट्वा राज्ञो हतान् बहून् यत् सैन्यं पश्यति स्म तत्तद् याति दिशो दश यथा ज्ञानेन चाज्ञानं यथा सूर्योदये तमः एवं भूमण्डलं सर्वं वशे चक्रे नरान्तकः एतूतं शरणं यातास्तदीयत्वात्पदे स्थितः एहतास्तत्सुतास्तेन स्थापितः करदः कृतः एतु युद्धोद्यता भूपास्तेऽपि सेवाकृतो भवन् तेषां पदेषु दैत्यांसो स्थापयेत् स्वस्य सम्मतान् पालयामास पृथिवीं समुद्रवलयाङ्किताम् आतङ्कभारसन्तप्ता देवदानवकिन्नरः मुनयो युर्गिरिगुहां यज्ञस्वाध्यायवर्जितः वेदत्यागस्य दोषेण मनसा चाभ्यसंश्रुतिः आतङ्काक्रान्तमनसो न तपस्याञ्च चक्रिये ततो नरान्तको दैत्यान् नागलोकजिगीषया प्रस्थापयत् सुबलिनो नानामायाविशारदान् ते तार्क्ष्यरूपः संयाता बभक्षुरुरगोत्तमान् असङ्ख्याता भक्षितास्तैः ततः शेषो ययौ पुरः मुक्ता फलानि रत्नानि सह नागाङ्गनायुतः अनेकदिव्यवस्त्राणि प्रगृह्य रुचिराणि सह तानि सर्वाणि दत्वैव सामचक्रे सुरैः सह शासनं परिजग्राह नरान्तकसमीरितं करभारं वार्षिकं स स्विचक्रेऽनन्तशीर्षकः तथापि दैत्यस्तत्राप्य स्थापयद्दैत्यपुङ्गवम् अनेकदैत्यसहितं सर्वाध्यक्षं रसातले आज्ञापयामास च तं तत्रस्थं स नरान्तकः
यदैव विकृतिं पश्ये रूरगाढां तदैव नः दूतमुखात् सूचयस्व हनिष्यामोऽखिलानहीन् इत्थं शिक्षाप्यतं ते तु दैत्यः सर्वे नरान्तकम् मृत्युलोके स्थितं याता वृत्तान्तं सर्वमब्रुवन् नरान्तकः सदा प्रैषिन् मृत्युपाताललोकजम् देवान्तकाय वृत्तान्तं सर्वस्यायमनुष्ठितम् उपायनानि सर्वाणि स्वर्लोके दुर्लभानि च देवान्तकोऽथा प्रैषेत्तं दुर्लभं यच्च भूतले एवं त्रैलोक्यराज्यं तौ चक्राते परमामुदा सोमकान्त उवाच कथमेतौ हतौ केन रूपेण तद्वदस्व मे केनास्त्रेण च शस्त्रेण ह्यवतारेण केन च भृगुरुवाच एवमेव कृतप्रश्नो व्यासमुचे चतुर्मुखः यां कथां परया प्रीत्या तामेव त्वां ब्रवीम्यहम् कौवाच दुर्जयौ वरगर्भौ तौ येन रूपेण घातिनौ येनावतारेण मुने येन शस्त्रेण चास्त्रतः सम्प्राप्ता ब्रह्मणा लोका देवाश्च स्वपदे स्थितः तत्सर्वं कथयिष्यामि सादरं श्रूयतां मुने व्यास उवाच देवान्तकस्य चरितं श्रुतं भक्त्या तवाननात् इदानीं वद मे ब्रह्मन् नरान्तकविचेष्टितं कौवाच शृणुष्वावहितो ब्रह्मन् सम्यक् सत्यवती सुत कथयिष्येऽधुना तत्तु दृष्ट्वा ते परमादरम् नरान्तको महिं गत्वा ननादैत्यगणान्वितः चकारकदनं राज्ञां मारयामास काश्चन सर्वे तं शरणं याता दृष्ट्वा राज्ञो हतान् बहून् यत् यत् सैन्यं पश्यति स्म तत्तद् याति दिशो दश यथा ज्ञानेन चाज्ञानं यथा सूर्योदये तमः एवं भूमण्डलं सर्वं वशे चक्रे नरान्तकः एतूतं शरणं यातास्तदीयत्वात्पदे स्थितः एहतास्तत्सुतास्तेन स्थापितः करदः कृतः एतु युद्धोद्यता भूपास्तेऽपि सेवाकृतो भवन् तेषां पदेषु दैत्यांशो स्थापयेत् स्वस्य सम्मतान् पालयामास पृथिवीं समुद्रवलयाङ्किताम् आतङ्कभारसन्तप्ता देवदानवकिन्नरः मुनयो युर्गिरिगुहां यज्ञस्वाध्यायवर्जितः वेदत्यागस्य दोषेण मनसा चाभ्यसंश्रुतिः आतङ्काक्रान्तमनसो न तपस्याञ्च चक्रिये ततो नरान्तको दैत्यान् नागलोकजिगीषया प्रस्थापयत् सुबलिनो नानामायाविशारदान् ते तार्क्ष्यरूपः संयाता बभक्षुरुरगोत्तमान् असङ्ख्याता भक्षितास्तैः ततः शेषो ययौ पुरः मुक्ता फलानि रत्नानि सह नागाङ्गनायुतः अनेकदिव्यवस्त्राणि प्रगृह्य रुचिराणि सह
तानि सर्वाणि दत्वैव सामचक्रे सुरैः सह शासनं परिजग्राह नरान्तकसमीरितं करभारं वार्षिकं स स्विचक्रेऽनन्तशीर्षकः तथापि दैत्यस्तत्राप्य स्थापयद्दैत्यपुङ्गवम् अनेकदैत्यसहितं सर्वाध्यक्षं रसातले आज्ञापयामास च तं तत्रस्थं स नरान्तकः यदैव विकृतिं पश्ये रुरगाणां तदैव नः दूतमुखात् सूचयस्व हनिष्यामोऽखिलानहीन् इत्थं शिक्षाप्यतं ते तु दैत्यः सर्वे नरान्तकं मृत्युलोके स्थितं याता वृत्तान्तं सर्वमब्रुवन् नरान्तकः सदा प्रैषिन् मृत्युपाताललोकजम् देवान्तकाय वृत्तान्तं सर्वस्यायमनुष्ठितम् उपायनानि सर्वाणि स्वर्लोके दुर्लभानि च देवान्तकोऽथा प्रैषेत्तं दुर्लभं यच्च भूतले एवं त्रैलोक्यराज्यं तौ चक्राते परमामुदा सोमकान्त उवाच कथमेतौ हतौ केन रूपेण तद्वदस्व मे केनास्त्रेण च शस्त्रेण ह्यवतारेण केन च भृगुरुवाच एवमेव कृतप्रश्नो व्यासमुचे चतुर्मुखः यां कथां परया प्रीत्या तामेव त्वां ब्रवीम्यहम् कौवाच दुर्जयौ वरगर्भौ तौ येन रूपेण घातिनौ येनावतारेण मुने येन शस्त्रेण चास्त्रतः सम्प्राप्ता ब्रह्मणा लोका देवाश्च स्वपदे स्थितः तत्सर्वं कथयिष्यामि सादरं श्रूयतां मुने इति गणेशस्तोत्रं सम्पूर्णम्।